द्विपञ्चाशः सर्गः दूतवधनिवारणम् तस्य तद्वचनम् श्रुत्वा वानरस्य महात्मनः आज्ञापयत्तस्य वधम् रावणक्रोधमूर्च्छितः वधे तस्य समाज्ञप्ते रावणेन दुरात्मना निवेदितवतो दौत्यम् नानुमेने विभीषणः तम् रक्षोऽधिपतिम् क्रुद्धम् तच्च कार्यमुपस्थितम् विदित्वा चिन्तयामास कार्यम् कार्यविधौ स्थितः निश्चितार्थस्ततः साम्ना पूज्यम् शत्रुजिदग्रजम् उवाच हितमत्यर्थम् वाक्यम् वाक्यविशारदः क्षमस्व रोषम् त्यज राक्षसेन्द्र प्रसीद मत्वाक्यमिदम् शृणुष्व वधम् न कुर्वन्ति परावरज्ञा दूतस्य सन्तो वसुधाधितेन्द्रः राजधर्मविरुद्धम् च लोकवृत्तेश्च गर्हितम् तव चासदृशम् वीर कपेरस्य प्रमापणम् धर्मज्ञश्च कृतज्ञश्च राजधर्मविशारदः परावरज्ञो भूतानाम् त्वमेव परमार्थवित् गृह्यन्ते यदि रोषेण त्वादृशोऽपि विपश्चितः ततः शास्त्रविपश्चित्वम् श्रम एव हि केवलम् तस्मात् प्रसीद शत्रुघ्न राक्षसेन्द्रदुरासदा युक्तायुक्तम् विनिश्चित्य दूते दण्डो विधीयताम् विभीषणवच श्रुत्वा रावणो राक्षसेश्वरः रोषेण महताविष्टो वाक्यमुत्तरमब्रवीत् न पापानाम् वधे पापम् विद्यते शत्रुसूदना तस्मादेनम् वधिष्यामि वानरम् पापकारिणम् अधर्ममूलम् बहुरोषयुक्तम् अनार्यजुष्टम् वचनम् निशम्य उवाच वाक्यम् परमार्थतत्त्वम् विभीषणो बुद्धिमताम् वरिष्ठः प्रसीद लङ्केश्वर राक्षसेन्द्र धर्मार्थयुक्तम् वचनम् शृणुष्व दूतानवध्यान् समरेषु राजन् सर्वेषु सर्वत्र वदन्ति सन्तः असंशयम् शत्रुरयम् प्रवृद्धः कृतम् ह्यनेनाप्रियमप्रमेयम् न दूतवध्याम् प्रवदन्ति सन्तो दूतस्य दृष्टा बहवो हि दण्डाः वैरूप्यमङ्गेषु कशाभिघातो मौण्ड्यम् तथा लक्षणसन्निपातः एतान् हि दूते प्रवदन्ति दण्डान् वधस्तु दूतस्य न श्रुतोऽपि कथम् च धर्मार्थ विनीतबुद्धिः परावरप्रत्ययनिश्चितार्थः भवद्विधः कोपवशे हि तिष्ठेत् कोपम् नियच्छन्ति हि सत्त्ववन्तः न धर्मवादे न च लोकवृत्ते न शास्त्रबुद्धिग्रहणेषु चापि विद्येत कश्चित्तव वीरतुल्यः त्वम् ह्युत्तमः सर्वसुरासुराणाम् शूरेण वीरेण निशाचरेन्द्र सुरासुराणामपि दुर्जयेन त्वया प्रगल्भाः सुरदैत्यसङ्घा जिताश्च युद्धेष्वसकृन्नरेन्द्राः इत्थम् विदस्यामरदैत्यशत्रोः शूरस्य वीरस्य तवाजितस्य कुर्वन्ति मूढा मनसो व्यलीकम् प्राणैर्वियुक्ता ननु ये पुराते न चाप्यस्य कपेर्घाते कञ्चित् पश्याम्यहम् गुणम् तेष्वयम् पात्यताम् दण्डो यैरयम् प्रेषितः कपिः साधुर्वा यदि वा साधुः परैरेष समर्पितः ब्रुवन् परार्थम् परवान् न दूतो वधमर्हति अपि चास्मिन् हते राजन् नान्यम् पश्यामि खेचरम् इह यः पुनरागच्छेत् परम् पारम् महोदधेः तस्मान्नास्य वधे यत्नः
कार्यपरपुरञ्जय भवान् सेन्द्रेषु देवेषु यत्नमास्थातुमर्हति अस्मिन् विनष्टे न हि दूतमन्यम् पश्यामि यस्तौ नरराजपुत्रौ युद्धाय युद्धप्रिय दुर्विनीता उद्योजयेद्दीर्घपथावरुद्धौ पराक्रमोत्साहमनस्विनाम् च सुरासुराणामपि दुर्जयेन त्वया मनोनन्दन नैऋतानाम् युद्धाय तिर्नाशयितुम् न युक्ता हिताश्च शूराश्च समाहिताश्च कुलेषु जाताश्च महागुणेषु मनस्विनः शस्त्रभृताम् वरिष्ठाः कोट्यग्रतस्ते सुभृताश्च योधाः तदेकदेशेन बलस्य तावत् केचित्तवादेशकृतोऽभियान्तु तौ राजपुत्रो विनिगृह्य मूढौ परेषु ते भावयितुम् प्रभावम् निशाचराणामधिपोऽनुजस्य विभीषणस्योत्तमवाक्यमिष्टम् जग्राह बुद्ध्या सुरलोकशत्रुः महाबलो राक्षसराजमुख्यः क्रोधम् च जातम् हृदये निरुध्य विभीषणोक्तम् वचनम् सुपूज्य उवाच रक्षोऽधिपतिर्महात्मा विभीषणम् शस्त्रभृताम् वरिष्ठम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् सुन्दरकाण्डे दूतवधनिवारणम् नाम 250 सर्गः।